नमस्काराः सुहृदः भवतां समेषां सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे हार्दिकं स्वागतम् अस्ति। अद्य एकाधिकशततमः पाठः प्रारभ्यते। विगते पाठे धूपधातुम् आरभ्य तुपधातुपर्यन्तं केषाञ्चित् धातूनां रूपाणि निगदितानि। ततः अग्रे अद्य तुम्पधातुमारभ्य यथासंभवं केषाञ्चित् धातूनां रूपाणि उच्यन्ते। प्रथमं तुम्पधातुः वर्तते। अयं मोपधः अस्ति। धातौ अन्त्यः वर्णः पकारः अस्ति, तस्मात् पूर्ववर्ती मकारः अस्ति। उपधायाम् अत्र इक् नास्ति, अतः लघुपद गुणो अस्य न भविष्यति। तुपधातुः लघुपदः अस्ति, तस्य गुणो भवति, तोपति इति रूपं भवति। अयं लघुपदः नास्ति, अतः गुणो न भवति। लटिति शपि रूपं भवति। लटि लकारे तुम्पति, तुम्पति तुम्पतः तुम्पन्ति, तुम्पसि तुम्पतः तुम्पतः, तुम्पामि तुम्पावः तुम्पामः। सर्वे धातवः तुपधातुम् आरभ्य त्रुम्फ धातु पर्यन्तम् अष्टौ धातवः सन्ति। एते सर्वे हिंसार्थाः सन्ति। हिंसनम् अर्थः अस्ति। तोपति हिंसति, तुम्पति हिंसति। तुम्प धातोः लिटि रूपाणि तुतुम्प, तुतुम्पतुः, तुतुम्पुः इत्यादीनि। लुटि तुम्पिता, लिटि तुम्पिष्यति, लोटि तुम्पतु, लङि अतुम्पत्, विधिलिङि तुम्प्येत्, आशीर्लिङि तुप्यात्। अत्र उपधायां यः मकारः श्रूयते सः वस्तुतः नकारः अस्ति। उपदेशे तस्य नकारस्य अनुस्वारे परसवर्णे कृते मकारः संजातः, अतः अयं लोपधः अस्ति। तस्य नकारस्य लोपो भवति। केन? अनिदिताम् हल उपधायाः किङ् इति। प्रत्ययः यः परः अस्ति सः कित् वर्तते। यासुट् किदाशिषि इत्यनेन तस्मिन् परे उपधानकार लोपे रूपं भवति तुप्यात्। कित्वादेव निषेधो भवति। तो आशीर्लिङि तुप्यात्, लुङि अतुम्पीत्, लिङि अतुम्पिष्यात् इति रूपाणि। अग्रे धातुः वर्तते त्रुप। त्रुप धातोः रूपाणि तथैव भवन्ति यथा तुप धातोः। अयं लघुपदः अस्ति, अतः शबादिषु परेषु गुणो भवति। लटि त्रोपति, लिटि तुत्रोप, तुत्रुपतुः, तुत्रुपुः। लुटि त्रोपिता, लृटि त्रोपिष्यति, लोटि त्रोपतु, लङि अत्रोपत्, विधिलिङि त्रोपेत्, आशीर्लिङि तृप्यात्, लुङि अत्रोपीत्, लिङि अत्रोपिष्यत्। अग्रे अस्ति त्रुम्प धातु। तुप तुम्प प्रथम द्वितीयौ यौ धातु तौ रेफरहितौ वर्तेते। तकारादि एतौ त्रुप त्रुम्प रेफादि रेफसहितौ वर्तेते। अयमेव भेदः, अन्यत् सर्वं समानम् अस्ति। त्रुम्प धातोः रूपाणि लटि त्रुम्पति, लिटि तुत्रुम्प, तुत्रुम्पतुः, तुत्रुम्पुः, लुटि त्रुम्पिता, लिटि त्रुम्पिष्यति, लोटि त्रुम्पतु, लङि अत्रुम्पत्, विधिलिङि त्रुम्पेत्, आशीर्लिङि मकार लोपे नकार लोपे। यह मकारः दृश्यते स वस्तुतः
नकारः अस्ति उपदेशे, तस्य लोपे तृप्यात् लुङि अतृम्पीत् लृङि अतृम्पिष्यत्। अग्रे तुफ तुम्फ एतौ द्वौ धातु वर्तेते। अत्र प्रथम द्वितीयाभ्यां धातुभ्यां भेदः कः अस्ति? प्रथम द्वितीययोः अन्त्यः वर्णः पकारः अस्ति, प्रवर्ग प्रथमः। अनयोः तुफ तुम्फ इत्यनयोः अन्त्यः वर्णः हकारः वर्तते। अन्त्यवर्णभेदः अस्ति, अन्यत् सर्वं समानम् अस्ति। यथा तुप धातोः रूपं तथैव तुफ धातोः रूपं, यथैव तुम्प धातोः तथैव तुम्फ धातोः। तुप धातोः रूपाणि लटि तोफति, लिटि तुतोफ तुतुफतु तुतुफु, लुटि तोफिता लिटि तोफिष्यति, लोटि तोफतु लङि अतोफात, विधिलिङि तोफेत, आशीर्लिङि तुफ्यात, लुङि अतोफीत, लृङि अतोफिष्यत। तुम्प धातोः लटि तुम्फति, लिटि तुतुम्फ तुतुम्फतुः तुतुम्फुः, लुटि तुम्फिता लिटि तुम्फिष्यति, लोटि तुम्फतु लङि अतुम्फत, विधिलिङि तुम्फेत, आशीर्लिङि नलोपे तुफ्यात, लुङि अतुम्फीत, लृङि अतुम्फिष्यत्। ततः अग्रे वर्तेते त्रुफ त्रुम्फ एतौ रेफादि वर्तेते। अयमेव भेदः तुफ तुम्फ इत्याभ्यां सह त्रुफ त्रुम्फ अनयोः धातुः। पूर्वोक्तयोः द्वयोः तुफ तुम्फ इत्यनयोः रेफो नास्ति, अनयोः त्रुफ त्रुम्फ इत्यनयोः रेफः आदिः वर्तते। अयमेव भेदः अस्ति। रूपाणि तथैव भवन्ति। त्रुफ धातोः लटि त्रोफति, लिटि तुत्रोफ तुत्रुफतुः तुत्रुफुः, लुटि त्रोफिता लृटि त्रोफिष्यति, लोटि त्रोफतु लङि अत्रोफात, विधिलिङि त्रोफेत, आशीर्लिङि तृप्त्यात्, लुङि अत्रोफीत, लृङि अत्रोफिष्यत्। एवं त्रुम्फ धातोः लटि त्रुम्फति, लिटि तुत्रुम्फ तुत्रुम्फतुः तुत्रुम्फुः, लुटि त्रुम्फिता लृटि त्रुम्फिष्यति, लोटि त्रुम्फतु लङि अत्रुम्फात्, विधिलिङि त्रुम्फेत, आशीर्लिङि तृप्यात् नलोपे, लुङि अत्रुम्फीत, लृङि अत्रुम्फिष्यत्। एवं च अष्टानाम् अपि धातूनां रूपाणि उक्तानि। अत्र ग्रन्थे अपि कानिचित् रूपाणि उक्तानि। यथा तोपति तुतोप, प्रथमस्य तुप धातोः लटि तोपति लिटि तुतोप इति रूपे उक्ते। तदनन्तरं द्वितीय धातोः तुम्प धातोः लटि तुम्पति लिटि तुतुम्प तुतुम्पतुः। प्रथम पुरुषैक वचने तुतुम्प, द्विवचने तुतुम्पतुः इति रूपद्वयं लिटि लकारे उक्तमस्ति। तत्र कश्चित् आशंकेत यत् तुतुम्पतुः इत्यत्र अतुसः कित्वात् तस्मिन् परे उपधानकारस्य लोपः कथं न भवति? शंका भवितुमर्हति। भवान् शंकते? भवतां शंका अस्ति? अस्ति। सा शंका समाधीयते ग्रन्थकारेण। किं समाधानं? संयोगात् परस्य लिटः कित्वा भावात् न लोपो न। अत्र अतुस् कित् नास्ति। कस्मात् कारणात् नास्ति? यतोहि असंयोगात् लिट् कित् इति कित्व विधायके सूत्रे उक्तम् असंयोगात् परः। असंयोगात् परः यः अपित् लिट् स किद् भवति। अतुस् अपित् अस्ति किन्तु संयोगात् परः अस्ति। धातौ मकार पकारयोः वर्णयोः संयोगो वर्तते, तस्मात् परः लिडादेशः भिन्नः यद्यपि अस्ति अतुस्
एवं उस इत्यादि द्विवचने ये प्रत्यय बहुवचने ये प्रत्यय ते संयोगात् परत्वात् हेतोः अतुषादीनां कित्वं नास्ति अतः कित् प्रत्यय परकत्वाभावात् न लोपो न भवति यथा कित्वं नास्ति तथैव ङित्वम् अपि नास्ति ङित्वं प्राप्तमेव नास्ति किति परे ङिति परे वा उपधान लोपो भवति अनिदितां हल उपधायाः किङिति इति सूत्रेण अत्र अतुषादीनां कित्वं नैव संभाव्यते धातौ मकार पकारयोः संयोगात् तस्मात् न लोपो न भवति अतएव तुतुम पतुः तुतुम्पुः एवमेव मध्यम पुरुषे तुतुम पथुः तुतुम पतुः तुतुम पथुः तुतुम प उत्तम पुरुषे तुतुम पिव इति रूपाणि भवन्ति एक वचने तु पित्वात् कित्वस्य काचित् शङ्कैव नासीत् अग्रे किमुक्तं किदाशिषि इति कित्वात् न लोपः तुप्यात् तुम धातोः आशीर्लिङ्गि रूपं भवति तुप्यात् तत्र उपधार नकार लोपो भवति कथं भवति यतो हि अत्र आशीर्लिङ्गि यः यासुट् वर्तते सः कित् वर्तते किदाशिषि आशिषि लिङ्गो यासुट् कित् स्यात् इति सूत्रेण यासुटः कित्वात् तस्मिन् परे उपधार नकारस्य लोपो भवति अतः तुप्यात् इति रूपं भवति एवमेव त्रुम्प धातोः एतेषाम् अपि आशीर्लिङ्गि उपधानकार लोपो भवति यथा तुम्प धातोः तुप्यात् तथैव त्रुम्प धातोः तृप्यात् तुम्प धातोः तुप्यात् त्रुम्प धातोः तृप्यात् रूपाणि भवन्ति प्रातुम्पतौ गविकर्तरि इति पारस्करादिगणे पाठात् सुट् प्रस्तुम्पति गौः अयं प्रयोगः साधितः तुम्प धातोः लटि रूपं भवति तुम्पति तत्र प्र इति उपसर्गयोगे प्रतुम्पति अत्र सुडागमो भवति प्रतुम्पति इत्यवस्थायां सुडागमो भवति केन भवति सुडागमः समासाश्रय विधौ प्रकरणे पठितं स्यात् भवद्भिः स्मर्यते न वा इति न जाने सुडागम विधायकं सूत्रमस्ति किमस्ति सूत्रं स्मर्यते पारस्कर प्रभृतीनि च संज्ञायाम् पारस्करादिगण पठिताः ये शब्दाः सन्ति तेषु संज्ञायां नाम्नि किं भवति सुडागमो भवति प्रथमः शब्दः अस्ति पारस्करः निपातनात् अनेन सूत्रेण सुडागमे कृते अयं शब्दः साध्यते पारस्करो नाम देशः देशस्य इयं संज्ञा वर्तते पारं करोति इति पारस्करः सुडागमा भावे संज्ञायाः अभावे किं रूपं भविष्यति पारकरः पारकर इति नाम्ना लेखनी पेन आपणे प्राप्यते पारकर नाम्ना पारकर तत्र रेफः स्वर विहीनः अस्ति पारकर शब्दे अत्र स्वर सहितः र वर्तते पारकरः पारं करोति इति पारकरः यदा संज्ञा नास्ति तदा यदि संज्ञा अस्ति तदा पारस्करः इति प्रयोगो भवति कथं भवति पारशब्दात् परस्य कर शब्दस्य सुडागमो भवति सुट्ठित्वात् आदिः भवति अनुबन्धलोपे सकारः शिष्यते तर्हि रूपं किं भवति पार स कर सम्मेलने
पारस्कर सौ पारस्करः। पारस्करादिगणे पठितः प्रसिद्धः एकः शब्दः अस्ति किष्किन्धा। किष्किन्धा शब्दः अपि तेन सूत्रेण सुडाङ् विधिना निपातनात् साध्यते। किम किम धा इति किष्किन्धा, किम किम दधाति इति किष्किन्धा। यत्र किम किम नास्ति अर्थात सर्वम् अपि अस्ति। किम किम वानर सैन्यं दधाति या सा किष्किन्धा। इयमपि संज्ञा वर्तते। कस्य संज्ञा अस्ति किष्किन्धा? पर्वत विशेषस्य संज्ञा वर्तते किष्किन्धा। कर्नाटक प्रान्ते वर्तते किष्किन्धा नाम पर्वतः। यत्र भगवतो हनुमतः जन्म अभवत् तत्र हनुमत् जन्म स्थानं वर्तते किष्किन्धायां पर्वते। भगवतो कपीन्द्रस्य जन्म स्थानम् अस्ति। गम्यतां तत् स्थानं। किम किम धा धा धातुः वर्तते तस्य क्युबन्तं रूपं धा। अत्र द्वौ किम शब्दौ वर्तेते। किम किम धा। तत्र प्रथमः यः किम शब्दः तस्य मकारस्य निपातनात् अनेन सूत्रेण लोपो भवति। एकेनैव सूत्रेण सर्वं कार्यं साध्यते निपातनात्। रूपं साधनीयं तदर्थं यत् यत् कर्तव्यं कार्यं तत् तत् क्रियते। पारस्कर प्रवृत्तिनि च संज्ञायाम् इति सूत्रेण किं भवति? प्रथमस्य किं शब्दस्य मकार लोपो भवति। तर्हि किम् अवशिष्टं? कि किं धा। द्वितीयस्य किमः मकारस्य अनुस्वारे परसवर्णे किन्धा इति भवति। कि किं धा। तदनन्तरं द्वितीयस्य किं शब्दस्य सुडागमो भवति। सुडागमे कृते किं रूपं जातं? कि स किन्धा। किस किन्धा। निपातनादेव सुटः सकारस्य मूर्धन्यादेशोऽपि करणीयः। सुडागमे सकारः दन्त्यः अस्ति। तस्य दन्त्यस्य सकारस्य षत्वं विधातव्यं। षत्वविधानार्थं सूत्रं नास्ति। यतोहि सुटः सकारः आदेश रूपोऽपि नास्ति। सुट आदेशो नास्ति। सुट आगमः अस्ति। किंच प्रत्ययावयवोऽपि नास्ति। सुट प्रत्ययः नास्ति। अतः निपातनादेव सकारस्य मूर्धन्यादेशो विधातव्यः। मूर्धन्यादेशे कृते सिद्धं रूपं किष्किन्धा। किष्किन्धा नाम पर्वतः संज्ञा अस्ति। अतः सुडागमो जातः। एवमेव पारस्करादिगणे अन्ये शब्दाः साध्यन्ते। तत्र कानिचित् गणसूत्राणि अपि वर्तन्ते। पारस्करादिगणे गणसूत्राणि सन्ति। एकं गणसूत्रम् अस्ति तद्बृहतोः करपत्योः करपत्योश्चोरदेवतयोः शुट् तलोपश्च गणसूत्रमस्ति। पारस्करादि गणसूत्रं किमस्ति? करदेवतयोः तद्बृहतोः करपत्योश्चोरदेवतयोः शुट् तलोपश्च। बृहत् सूत्रमस्ति। किं भवति अनेन? पारस्करादिगण पठितेन गणसूत्रेण किं भवति? तद्बृहतोः यौ दकार तकारौ तयोर्लोपो भवति। तद् शब्दे दकारः अस्ति। तस्य दकारस्य लोपो भवति। कः शब्दः साधनीयः? तस्करः। तस्य अर्थः कः भवति? चौरः।
तस्करः चोरः। तत् करोति इति तस्करः। तत् अर्थात चौर्यं कार्यं गर्ह्यं करोति संपादयति इति तस्करः। क्री धातोः ट प्रत्यये कृत संज्ञकः टः प्रत्ययो भवति। केन सूत्रेण भवति? क्रियो हेतु ताच्छील्यानुलोम्यसु। अनेन सूत्रेण क्रिय धातोः ट प्रत्ययो भवति। ट प्रत्यये टकारस्य संज्ञायां लोपे अकारः अवशिष्यते। तस्मिन् अ प्रत्यये परे धातोः ऋकारस्य गुणो भवति। रप्रः भवति। अर आदेशो भवति। किं रूपं जायते? कर असम्मेलने कर। कर इति क्रिय धातोः ट प्रत्ययान्तस्य रूपं वर्तते। कर तद अग्रे कर अस्ति। तद शब्दस्य दकारस्य लोपो भवति। लोपे कृते त कर। अकर शब्दस्य सुडागमो भवति। सुडागमे कृते किं रूपं जातं? तस्कर। सौ तस्करः। तस्करोऽपि सिद्धा चौरस्य संज्ञा। एवमेव बृहस्पति शब्दः साध्यते। बृहस्पतिः बृहत्याः पतिः बृहस्पतिः। बृहति नाम वाक्। बृहति वाक् तस्याः वाचः यः पतिः सः बृहस्पतिः। अतएव बृहस्पतिः उच्यते वाचस्पतिः। बृहस्पतिः एव वाचस्पतिः अस्ति। वाचस्पतिः संज्ञा अस्ति बृहस्पतिः। समासे कृते बृहति शब्दस्य कुक्कुट्यादीनां मंडादिषु इति वचनेन पुंबद् भावो भवति। बृहति शब्दः स्त्रीलिङ्गः। तस्य पुंबद् भावे बृहत् इति रूपं भवति। बृहत् अग्रे पतिः। तत्र बृहतः तकारस्य अनेन गणसूत्रेण लोपो भवति। किं गणसूत्रमस्ति स्मर्यते? वारत्रयम् उक्तं। तद् बृहतोः करपत्योश्चोरदेवतयोः सुट् तकार लोपश्च। तो बृहत् शब्दस्य तकारस्य लोपो भवति। लोपे कृते किं रूपं? बृहपति। अपति शब्दस्य सुडागमो भवति। रूपं सिद्धं बृहस्पतिः। तस्करः अपि साध्यते बृहस्पतिरपि साध्यते एकेनैव सूत्रेण। इदम् एकं गणसूत्रम्। एवमेव अन्यानि अपि तत्र गणसूत्राणि सन्ति। प्रायस्य चित्ति चित्तयोः इति गणसूत्रम् अस्ति। प्रायस्य चित्ति चित्तयोः। प्राय शब्दात् परः यः चित्ति शब्दः चित्त शब्दश्च तयोः सुडागमो भवति। सुडागमे कृते सुटः सकारस्य च्युत्वेन चकारे परे तालव्यादेशे रूपं भवति प्रायश्चित्तिः। प्रायश्चित्तम्। अर्थः कः? प्रायश्चित्तिः इत्यस्य वा प्रायश्चित्तम् इत्यस्य अर्थः कः? तत्र शास्त्रकारैः स्मृतिकारैः उक्तमस्ति प्रायं पापं विजानीयात् चित्तं तस्यैव शोधनम्। प्रायश्चित्तं नाम पापशोधनम्। येन तपसा पापानि शोध्यन्ते। पूर्वकृतानि यानि पापानि तानि येन कृच्छ्रेण तपसा शोध्यन्ते दूरीक्रियन्ते क्रियन्ते तानि कर्माणि भवति प्रायश्चित्तकर्माणि।
नित्य नैमित्तिक प्रायश्चित्तोपासना अनुष्ठानेन निर्गत निखिल कल्मषतया नितांत निर्मल स्वांत प्रमाता अधिकारी वेदांताध्ययनस्य अधिकारी कः भवति यस्य चित्तं नितान्तं निर्मलं संजातं चित्त नैर्मल्यं कुतः आगच्छति कथं भवति नित्यानां कर्मणां नैमित्तिकानां कर्मणां प्रायश्चित्तानां कर्मणां नित्य नैमित्तिक प्रायश्चित्तोपासना अनुष्ठानेन उपासनानां च अनुष्ठानेन किं भवति निर्गत निखिल कल्मषतया चेतसि यानि यानि कल्मषाणि सन्ति तानि सर्वाणि निर्गतानि भवन्ति तेन चित्तशुद्धिर्भवति चित्तशुद्धौ सत्यां यस्य अधिकारिणः स्वान्तं निर्मलं भवति सः भवति प्रमाता अधिकारी वेदांत दर्शनस्य पठितं वेदांत शास्त्रे प्राथमिकः ग्रन्थो वर्तते कः वेदांत सारः सदानंद प्रणीतः पठितमस्ति भवतां पाठ्यक्रमे अस्ति प्रायश्चित्त शब्दस्य अर्थः अवगतः प्रायः पापं विजानीयात् चित्तं तस्यैव शोधनम् दुष्कर्मणां शोधनार्थं यत् तपः तत् प्रायश्चित्तम् यादृशं दुष्कर्म भवति तस्य शोधनाय तादृशम् एव कृच्छ्रं तपोपि भवति प्रायश्चित्त शब्दस्य सिद्धिः जाता तत्रैव पारस्करादिगणे इदमपि गणसूत्रं वर्तते यत् अत्र उद्धृतं किमुद्धृतम् अस्ति प्रातुम्पतौ गविकर्तरि इति इदं किमस्ति गणसूत्रम् अस्ति कुत्र पारस्करादिगणे पाठात् पारस्करादिगणे अस्य गणसूत्रस्य पाठो वर्तते अनेन अपि गणसूत्रेण सुडागमो विधीयते कुत्र प्रात् प्र इति उपसर्गात् तुम्पतौ तुम्प धातौ परे सति तस्य धातोः सुडागमो भवति प्र तुम्पति अत्र प्र इति उपसर्गात् परः तुम्प धातुः अस्ति तस्य सुड् भवति कदा भवति गवि कर्तरि यदा कर्ता क्रियायाः कर्ता भवति कर्तृनिष्ठैव क्रिया भवति व्यापारो भवति यदा कर्ता गौः स्यात् तदा अन्यस्मिन् कर्तरि न गवि एव कर्तरि सति अतएव प्रस्तुम्पति गौः इति लिखितं वर्तते तुम्प धातोः सुडागमे कृते किं रूपं जातं प्रस्तुम्पति प्रस्तुम्पति प्रस्तुम्पतः प्रस्तुम्पन्ति एवं प्रकारेण रूपाणि भविष्यन्ति सर्वेषु लकारेषु तुतुम्प तत्रापि प्र इति उपसर्गयोगे प्रतुतुम्प सुडागमे प्रस्तुतुम्प प्रस्तुम्पिता प्रस्तुम्पिष्यति प्रस्तुम्पतु एवं प्रकारेण रूपाणि भवन्ति इदं स्मारितं पारस्करादिगणसूत्रं स्मारितं पाठात् सुट् प्रस्तुम्पति गौः स्तिपः निर्देशात् यङ्लुकि न स्तिपाशपानुबन्धेन निर्दिष्टं यद् गणेन च यत्रैकाच् ग्रहणं चैव पञ्चैतानि न यङ्लुकि यङ्लुकि एतानि पञ्च कार्याणि न प्रवर्तन्ते यत्र स्तिपा निर्देशो वर्तते अत्र वर्तते स्तिपा निर्देशः तुम्पतौ तुम्प धातोः स्तिपि प्रत्यये तुम्पतिः इति प्रातिपदिकं तस्य प्रातिपदिकस्य सप्तम्येकवचने रूपं वर्तते तुम्पतौ तुम्पतौ इति निर्देशः अस्ति स्तिप् प्रत्यय विशिष्टः
अतएव अस्य गणसूत्रस्य प्रवृत्तिः यङ् लुकि न भवति। अतः तुम्प धातोः यङि प्रत्यये कृते तस्य यङः लुकि सति यद् रूपं भवति, किं रूपं भवति यङ् लुगन्तं? तो तुम पीति, तुम्प धातोः यङ् लुगन्तं रूपमस्ति तो तुम पीति। तत्र प्र इति उपसर्गयोगे प्र तो तुम पीति अत्र सुडागमो न भवति, यतः यतो हि सुडागम विधायके गणसूत्रे स्थिपा निर्देशो वर्तते, अतः तस्य प्रवृत्तिः यङ् लुकि न भवति। प्रतो तुम पीति। अग्रे त्रोपति त्रुप धातोः रूपं त्रुम्पति त्रुम्प धातोः तोपति तुफ धातोः तुम्फति तुम्फ धातोः त्रोफति त्रुफ धातोः त्रुम्फति त्रुम्फ धातोः। यह आद्यौ द्वौ पंचम षष्ठौ च नीरेफाः अष्टौ यौ अष्टौ ये धातवः उक्ताः तत्र प्रथम द्वितीयौ पंचम षष्ठौ च यौ धातु तौ रेफरहितौ वर्तेते। तुप तुम्प किंच तुफ तुम्फ, एते चत्वारः धातवः रेफरहिताः सन्ति, अन्ये चत्वारः सरेफाः सन्ति। अन्ये सरेफाः चत्वारः रेफसहिताः सन्ति। त्रुप त्रुम्प त्रुफ त्रुम्फ एते सरेफाः सन्ति। आद्याश्चत्वारः प्रथमान्ताः, तुप तुपम आरभ्य तुप तुम्प त्रुप त्रुम्प एते चत्वारः प्रथमान्ताः अर्थात् पकारान्ताः। वर्गीय प्रथमः वर्णः पकारः, पकारान्ताः सन्ति। अन्ये चत्वारः फकारान्ताः सन्ति। ततो द्वितीयान्ताः। अष्टावपि उकारवन्तः, सर्वेषु धातुषु उकारः वर्तते। भवतु अतएव अद्य अत्रैव पाठविरामः क्रियते। ओम शांति शांति शांति।